ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे वाग्वदी परमेश्वरौ। अवजानासि मां यस्मादतस्ते न भविष्यति। अवजानासि मां यस्मादतस्ते न भविष्यति। अवजानासि मां यस्मादतस्ते न भविष्यति। मत्प्रसूतिमनाराध्य प्रजेति त्वां शशापसा। मत्प्रसूतिमनाराध्य प्रजेति त्वां शशापसा। मत्प्रसूतिमनाराध्य प्रजेति त्वां शशापसा। अवजानासि मां यस्मात् अतः ते न भविष्यति। मत्प्रसूतिं अनाराध्य प्रजा इति त्वां शशाप सा। शशाप शशाप and avajanasi. अवजान शशाप का शशाप सा शशाप काम शशाप त्वां शशाप किमिति किमिति मत्प्रसूतिं न भविष्यति इति न भविष्यति इति न भविष्यति इति शशाप का न भविष्यति इति का न भविष्यति इति प्रजा प्रजा न भविष्यति इति प्रजा न भविष्यति किं कृत्वा किम् अकृत्वा इति वक्तव्यम्। अनाराध्य अनाराध्य कामनाराध्य कामनाराध्य मत्प्रसूतिम् अनाराध्य। अवजानासि यस्माद् माम् अवजानासि अतः मत्प्रसूतिम् अनाराध्य ते प्रजा न भविष्यति इति सा त्वां शशाप। मां यस्मात् माम् अवजानासि यस्मात् माम् अवजानासि अतः मत्प्रसूतिम् अनाराध्य मत्प्रसूतिम् अनाराध्य ते प्रजा न भविष्यति इति सा त्वां शशाप। सा त्वां शशाप। तत्र कामधेनुः आसीत्। सा किमुक्तवती? यस्मात् माम् अवजानासि। अवजानासि नाम तिरस्करोषि। तिरस्कारः नाम ज्ञायते? तिरस्कारः नाम डिक्लैनिंग। As you have declined me, यस्मात् यतः यस्मात् कारणात् मां तिरस्करोषि अतः तस्मात् हेतोः because of that मत् प्रसूतिम् अनाराध्य मम सन्ततिं प्रसूतिः नाम सन्तति मम सन्ततिम् अनाराध्य नाम आराधनम् अकृत्वा पूजाम् अकृत्वा ते नाम तव दिलीपस्य प्रजा नाम सन्ततिः न भविष्यति इति सा नाम कामधेनुः सुरभिः त्वां शशाप त्वां शपितवती।
अवगतम्? Because of not respecting, like rejecting Kamadhenu, rejecting Kamadhenu. That is not actually considering that she is there and doing one pradakshina. She got angry over that. And enna shapam, what shapam? Mat prasuti manaradhya, mama santati manaradhya. Mama santati nama, what is santati? My progeny. Mama santatim anaradhya apujayitva, without doing puja to my santati, you will not obtain. Yes. Avajanasi. Ava ityupasarga purvaka ज्ञाधातोः मध्यम पुरुष एकवचन लटि मध्यम पुरुष एकवचनानि इति मध्यम पुरुष एकवचनान्तं रूपं मां दकारान्त त्रिषुलिङ्गेषु अस्मिन् शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं यस्मात् अव्यय यस्मात् अव्ययपदं किं वा दकारान्त यत् शब्दः त्रिषुलिङ्गेषु कथं भवति? यत् शब्दः त्रिषुलिङ्गेषु अस्ति वा? यस् पुंलिङ्ग दकारान्त पुंलिङ्ग यत् शब्दस्य पंचमी विभक्ति एकवचनान्तं रूपम् अतः अव्ययपदं ते अकारान्त दकारान्त त्रिषुलिङ्गेषु शब्दस्य युष्मत् शब्दं वा तव ते त्रिषुलिङ्गेषु युष्मत् शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं न अव्ययपदं भविष्यति भूधातोः लृट् लकारे प्रथम पुरुष एकवचनान्तं रूपं मत्प्रसूतिं ईकारान्त पुंलिङ्ग मत्प्रसूति शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपम् अनाराध्य ल्यप् प्रत्ययान्त प्रजा आकारान्त स्त्रीलिंग प्रजा शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपम् इति अव्ययपदं त्वां दकारान्त त्रिषुलिङ्गेषु युष्मत् शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं शशाप लोट् लक् शप आक्रोश इति धातोः लिटि लिट् धातुः लिट् लकारे प्रथम पुरुष एकवचनान्तं रूपं सा दकारान्त स्त्रीलिंग तत्शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपम् मत्प्रसूतिः मत्प्रसूतिं मम प्रसूतिः मत्प्रसूतिः तां मत्प्रसूतिं okay once recite this shloka अवजानासि मां यस्मादतस्ते न भविष्यति मत्प्रसूतिमनाराध्य प्रजेति त्वां शशापसा सशापो न त्वया राजन्न च सारथिना श्रुतः सशापो न त्वया राजन्न च सारथिना श्रुतः सशापो न त्वया राजन्न न च सारथिना श्रुतः नदत्याकाशगङ्गाया स्रोतस्युद्धामदिग्गजे नदत्याकाशगङ्गाया स्रोतस्युद्धाम
दामदिग्गज गजे नदत्याकाशगङ्गाया स्रोतस्दामदिग्गजे सः शापः न त्वया राजन् न च सारथिना श्रुतः नदति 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 आकाशगङ्गायाः स्रोतः स्रोतसि स्रोतसि उद्दामदिग्गजे. I tell the Anvaya here. हे राजन् सः शापः न त्वया न च सारथिना श्रुतः आसीत्. ओके. आकाशगङ्गायाः उद्दामदिग्गजे स्रोतसि नदति सति न श्रुतः. Okay, so you have to tell it like, हे राजन् सः शापः न त्वया न च सारथिना वा आकाशगङ्गायाः उद्दामदिग्गजे स्रोतसि नदति सति न श्रुतः आसीत्. Okay, so here it is like, हे राजन्, ओ राजा, सः शापः, यः शापः सुरभि नाम तत्र कामधेनुना कन दत्तः शापः त्वया नाम दिलीपेन वा तस्य सारथिना वा न श्रुतः. किमर्थम् इति चेत् आकाशगङ्गायाः, आकाशगङ्गा नाम मन्दाकिनी गङ्गा, गङ्गा प्रवहति कुत्र, स्वर्गलोके अपि गङ्गा प्रवहति. तस्याः स्रोतसि नदति सति. सो व्हेन द गङ्गा फ्लोस्, स्रोतः नाम किं, प्रवाहः. गङ्गायाः प्रवाहः नदति सति, व्हेन इट फ्लोस् it makes sound, right? Here it is a sati saptami. Sati saptami meaning even though the vibhakti will be in saptami vibhakti, but the meaning will be in prathama vibhakti. So while the Akashaganga's flow was making sound, that is also how is the Akashaganga's flow, Uddama Diggaje Nadati Sati, Shrotasi. So we have the Diggajas. You know the Diggajas? So we have 8 directions. So we have 8 Diggajas. Okay. For each and every direction, we have one Gaja to it. We have names also. In Amarakosha, we have this. Okay. Pushpadantas sarvabhoma suprati kaschadiggajah. The previous slokas will get that. Amarakosham you pannaliya? Pannanuma. Amarakosham fulla pannala. Shlokamku endha shlokamku mudiyadho adukku na ezhudi. Okay. Super. तस्सार्वभौमः सुप्रति कश्चिदिग्गजाः इतोपि अस्ति वा? करिण्यो भ्रमुकपिला पिङ्गलानुपमाः क्रमात् ताम्रपर्णीषु भ्रदन्ती चाङ्गना चाञ्जनावती क्लीबे. ततः प्राक् सुप्रति कश्चिदिग्गजाः इत्यस्ति खलु. ततः प्राक् कः श्लोकः अस्ति, कथमस्ति? ऐरावतः पुण्डरीको वामनः कुमुदोऽञ्जनः पुष्पदन्तः सार्वभौमः सुप्रति कश्चिदिग्गजाः. Airavata, because Airavata is the what you call the elephant for Indra. Why? Because the eastern direction, the adhipati of Purvadik is what? Indra. Indro vannih pitrupatihi. Indro vannih pitrupatir nairruto varuno marut. Kuber Ishaf Patayaf Purvadi Nam Dishankramat. So these are the 8 Dikpalakas. So each and every Dikpalaka will have one Diggaja. Airavata
पुण्डरीकः वामनः कुमुदोऽञ्जनः पुष्पदन्तः सार्वभौमः सुप्रतीकश्च दिग्गजाः. So each and every Dikpalaka will have one Diggaja. So in that pravaha, how is that pravaha srotaha? It is Uddama Diggaje Srotasi. So the Diggaja, the Diggajas came there to play. So they are Uddama. Uddama means Damna, Udgata. They are making a lot of noise. In the Ganga. So therefore, because of the Ganga having its own sound and even the Diggajas making sound, you are not able to listen. Not you, nor your Sarathi. You are able to listen to this Shapa. So therefore, you don't know that you are having this Shapa. सः दकारान्त पुंलिंग तत्शब्दस्य प्रथमाविभक्ति एकवचनान्तं रूपं शापः अकारान्त पुंलिंग शाप शब्दस्य प्रथमाविभक्ति एकवचनान्तं रूपं न अव्ययपदं त्वया दकारान्त त्रिषुलिङ्गेषु युष्मत् शब्दस्य तृतीयाविभक्ति एकवचनान्तं रूपं राजन् हे राजन् नकारान्त पुंलिंग राजन् शब्दस्य संबोधना विभक्ति एकवचनान्तं रूपं च अव्ययपदं सारथिना ईकारान्त पुंलिंग सारथि शब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं श्रुतः अकारान्त पुंलिंग श्रुत शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं नदति iti, here it is saptami because it is sati saptami. Nadan, nadati iti nadan. So like pachati. Takaranta saptami. तकारान्त पुंलिंग तकारान्त पुंलिंग नदन शब्दस्य सप्तमी आकाशगंगायाः आकारान्त स्त्रीलिंग आकाशगंगा शब्दस्य सप्तमी विभक्ति षष्ठी विभक्ति एकवचनान्तं रूपं स्रोतसि सकारान्त नपुंसकलिंग. Then nadati is also napumsakalinga. Srotasi nadati sati, right? Nadat nadati nadanti. Therefore srotaha also. Sakaranta napumsakalinga srota shabdasya saptami bhakti. सप्तमी भक्ति एकवचनान्तं. Uddama diggaje. अकारान्त पुंलिंग उद्दाम It is a visheshanam for srotasi. So therefore it is also napumsakalinga. अकारान्त नपुंसकलिंग उद्दाम दिग्गज शब्दस्य सप्तमी विभक्ति एकवचनान्तं रूपम्. उद्दामानः दिग्गजाः यस्मिन् ततो उद्दाम दिग्गजं तस्मिन् उद्दाम दिग्गजे. So it's a बहुव्रीहि. Once recite the shloka. सशापो न त्वया राजन्न च सारथिना श्रुतः नदत्याकाशगङ्गाया स्रोतस्युद्दाम दिग्गजे.